पात्र मध्ये स्थितं देवं भ्रामितं विधियोपरि अंगलग्नं मनुष्याणां सर्वं पापं सर्वं दुःखं सर्वं कष्टं सर्वं विघ्नं विनिश्यति तदेवाग्निस्तदा द्वितीयस्तद्वायुस्तद्चन्द्रमाः तदेव शुक्रं तद्ब्रह्मता आपः स प्रजापतिः गणेशाम्बिकयो सहितेन महामायी मातेश्वरी महाकाली महालक्ष्मी त्रिगुणात्मस्वरूपिणी दुर्गादेव्यै नमः श्रीबालकृष्णादिदेवताभ्यो नमः सारग्रामदेवताभ्यो नमः श्रीयन्त्रस्थमहालक्ष्मी श्रीयन्त्रस्थदेवताभ्यो नमः महालक्ष्मी नमः श्री हनुमद्देवताभ्यो नमः विराजितुपस्थित सर्वेभ्यो देवी देवताभ्यो नमः ततो श्री महामृत्युञ्जय देवताभ्यो नमः श्री भवानी शंकराभ्यां नमः उमा महेश्वराभ्यां नमः आरार्तिक्यम् अभिवन्दनं तत स्वात्मानम् अभिवन्दनं च Thank you.